व्याख्या मुद्रां करसरसिजैः पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अमलानश्रीरमृतविशदैरंशुविप्लावयन्माम् आविर्भूयाद्दनघमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृतशौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृतशौर्यम् इति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते एतस्मिन् महाभाष्यव्याख्याने। मान्याः यथा जानन्ति साम्प्रतं महाभाष्यस्य तृतीयाध्यायस्य चतुर्थपादस्य तत्रापि समानकर्तृकयोः पूर्वकाले इति सूत्रस्य व्याख्यानं चलति। ह्यः अत्र प्रश्नः उत्थापितः यत् अत्र यत् एवं भूतः प्रयोगः कश्चन वर्तते यत् स्नात्वा भुक्त्वा पीत्वा व्रजति तत्र न भवितुमर्हति यतो हि समानकर्तृकयोः पूर्वकाले इति सूत्रे समानकर्तृकयोः इति द्विवचनं वर्तते। तर्हि समानकर्तृकयोः इति तत्र द्विवचनसत्वात् बहुषु क्रियापदेषु सत्सु तत्र अनेन सूत्रेण प्रत्ययः न भविष्यति। यत्र त्रयः चत्वारः वा धातवः सन्ति पूर्वकालकत्वेन सन्तः तदा ते भाष्यकारः कथितवान् समानकर्तृकरिति बहुषु न प्राप्नोति स्नात्वा भुक्त्वा पीत्वा व्रजति। प्रश्नः सञ्जातः किं पुनः कारणं न सिद्ध्यति द्विवचन निर्देशात् द्विर्वचनस्य निर्देशः वर्तते। द्विर्वचनेन अयं निर्देशः क्रियते तेन द्वयोरेव पौर्वकाल्ये स्यात् बहुनां न स्यात् एवं रूपेण आशंका कृता आसीत्। एतस्मिन् विषये भाष्यकारः समादधाति अनेन वार्तिकेन सिद्धं तु क्रियाप्रधानत्वात्। अर्थात् अत्र क्रियायाः प्राधान्यं वर्तते। सिद्धमेतत् कथं क्रियाप्रधानत्वात् क्रियाप्रधानः अयं निर्देशः अस्ति। द्विवचनेन यः निर्देशः सः निर्देशः अत्र विवक्षितः नास्ति। अतएत्र नात्र निर्देशः तन्त्रम्। प्रश्नः भवति यदा तन्त्रम् अस्ति तदा समानकर्तृकयोः पूर्वकाले इत्यस्य स्थले समानकर्तृकेषु पूर्वकाले इत्येव कथनीयं स्यात्। किमर्थं द्विवचने निर्देशः? एषा अपि शंका भवितुमर्हति। भाष्यकारस्य कथनमस्ति यत् कथं पुनः तेनैव नाम निर्देशः कृते तच्च अतन्त्रं स्यात्। अर्थात् द्विवचने निर्देशः कृते द्विवचनम् अतन्त्रमस्ति तन्त्रमस्ति बहुवचनं। तर्हि बहुवचनेन भी निर्देशः कथं न कृतः वर्तते इति प्रश्नः सञ्जातः। तदा उच्यते एवं तत्र न शङ्कनीयम् तत्कारी च भवान् तद्वेषी च। अर्थात सर्वत्र एवं भूतः प्रश्नः न करणीयः एवं कथं जाता है एवं कथं जाता है एवं कथं जाता है तत् कथं वर्तते। तो सर्वत्र तत् तत् करोति तत्कारी। अतएव तद्वेषी च यस्यापि प्रयोगः भवति तस्मिन् विषये दोषमेव पश्यति तद्वेषी च वर्तते।
किंतु एवं नास्ति। तत्र निर्विभक्तिं न प्रयुञ्जीत इति नियमः। निर्विभक्तिकस्य प्रयोगः न भवति। प्रयोग विषये विभक्त्यन्तम् एव पदं गृह्यते इति कृत्वा येन केनापि विभक्त्यन्ते निर्देशः करणीयः। अत्र द्विवचने निर्देशः कृतः, अतः अत्र तस्मिन् विषये शङ्का न करणीया। अतः भाष्यकारः कथयति नान्तरीयकत्वात् तत्र द्विवचनेन निर्देशः क्रियते। नान्तरीयकत्वात् येन विना यत् अनुपन्नं तत्तस्य नान्तरीयकम्। अत्र विभक्ति प्रयोगं विना तत्र शब्दस्य प्रयोगः न भवितुमर्हति। अपदं न प्रयुञ्जीत इति रीत्या। अतः विभक्ति निर्देशः तत्र करणीयः। द्विवचने निर्देशः कृतः वर्तते। अनेन किम् आयातम्? कारणमित्थमस्ति। वाक्यं तथा प्रयुक्तं भवति। यस्य बोद्धुः यावदावश्यकं तावत् गृह्णाति, यच्चानवश्यकं तन्न गृह्णाति। यथा उदकार्थी जलाशयं गत्वा यावता उदकेन प्रयोजनं तावत् गृह्णाति, अधिकं न्यूनं न गृह्णाति इत्यर्थः। एवमेव अपरमपि उदाहरणम् अत्र दत्तं भगवता भाष्यकारेण। यथा कश्चित् धन तत्र अन्नार्थी शालिकलापं सतुषं सपलाशम् आहरति। अन्नार्थी यः वर्तते, तो शाली अन्नं गृह्णार्थं तत्र सपलालं सतुषं तत्र शालिकलापं गृह्णाति। नान्तरीयकत्वात्। क्यों ही कृषि तत्र क्षेत्रे यत् शालिकलापं वर्तते तच्च सतुषं सपलालं वर्तते। तो नान्तरीयकता तत्स्य ग्रहणं करोति। स च यावत् आदेयं तावत् आदाय तुषपलालानि उत्सृजति त्यजति इत्यर्थः। तान् न गृह्णाति। तस्य प्रयोजनं तत्र भक्षणाय नास्ति, अतः तस्य त्यागं विदधाति। तो स यावद् आदेयं तावद् आदाय शकलकण्टक एवं रूपेण कश्चित् मांसार्थी वर्तते, सः मत्स्यान् सशकलान् सकण्टकान् आहरति। किंतु नान्तरीयकत्वात् स यावद् आदेयं तावत् आदाय शकलकण्टकानि उत्सृजति, तान् न गृह्णाति। एवं इहापि नान्तरीयकत्वात् द्विवचने निर्देशः क्रियते। न हि यत्र निर्देशः तन्त्रम्, अर्थात् तत्र निर्देशत्वेन तत्र समान कर्तृकस्य ग्रहणं भवति। अत्र समान कर्तृकयोः पूर्वकाल समान कर्तृकयोः क्रिययोः पूर्वकाले यः वर्तते या क्रिया तद्वाचकात् धातोः त्यक्त्वा प्रत्ययः भवति। एवं रूपेण अत्र तस्य निर्देशः तथा अनावश्यक तत्र ग्रहणं तत्र द्विवचनस्य ग्रहणं न करणीयं भवति। एवं अत्र समाहितवान् भाष्यकारः। एवं विहापि नान्तरिकात् द्विवचने निर्देशः क्रियते, न यत्र निर्देशः तन्त्रं। निर्देशानां द्विवचन निर्देशः तत्र तन्त्रं विवक्षितं नास्ति इत्यर्थः। अत्र केवलं द्वयो एव ग्रहणं करणीयं, यत्र बह्व्यः क्रियाः सन्ति तद्वाचकेभ्यः धातुभ्यः तत् कार्यं न भवति इति तस्य ग्रहणं करणीयम्। एवं तत्र तथा नास्ति। एवमपि इतः अनन्तरमपि किञ्चित् समाधानं वदति भाष्यकारः।
एवमपि कथयति एवमपि लोक विज्ञानात् इति अर्थः। लोक विज्ञानात् न सिद्ध्यति, लोक विज्ञानात् न सिद्ध्यति, लोक विज्ञानात् न सिद्धं न भवति। कथं? लोके तावत् एवं भवति, यस्य निर्देशः तस्य विग्रहणं भवति। लोके एवम् अस्ति, यस्य निर्देशः भवति तस्य विग्रहणं भवति। कथं? यदा तत्र लोके ब्राह्मणानां क्षत्रियाणां वा वैश्यानां वा केषाञ्चिदपि मनुष्यविशेषाणां वा समुदायः वर्तते, तत्र उच्यते ब्राह्मणानां यः पूर्वः सः आनीयताम् इत्युक्ते तत्र यः सर्वथा पूर्वः वर्तते, पंक्तौ अग्रे वर्तते, स एव आनीयते। ब्राह्मणानां पूर्वानानित्यम् इत्युक्ते सर्वपूर्वः आनीयते एवं लोके दृश्यते। एवम् इहापि सर्वपूर्वायाः क्रियायाः प्राप्नोति। तो सर्वपूर्वात्र क्रिया वर्तते यथा स्नात्वा पीत्वा भुक्त्वा ब्रजति, तृष्णा धातुः वर्तते। तस्मात् एव अत्र स्यात्, पीत्वा भुक्त्वा इत्यत्र न स्यात् इति तत्र दोषः आपतति। एवं इहापि सपूर्वायाः क्रियायाः प्राप्नोति। उच्यते अनंत वचनात् तु सिद्धम्, अनंत वचनात् तु सिद्धम्, समान कर्तृकयोः अनन्त्यस्य इति वक्तव्यम्। समान कर्तृकयोः अनन्त्यस्य इति वक्तव्यम्। अर्थात् यत् अन्त्यं नास्ति तस्य सर्वस्य भवति, अनन्त्यस्य इति कथनीयम्। एवं रूपेण सर्वस्य स्यात्। स्नात्वा इति स्यात्, भुक्त्वा पीत्वा इति स्यात्, भुक्त्वा इत्यत्रापि स्यात्, सर्वत्र स्यात्। ब्रजति इत्यतो हि अन्त्याक्रिया वर्तते, तस्मात् एव पूर्वाः क्रियाः सर्वाः सन्ति इति कृत्वा तेभ्यः स्यात्, एतस्य तु न भविष्यति। अत्र उच्यते भवतु न, एतस्य सिद्धिः तु भवितुमर्हति, किन्तु सूत्रभेदः भवति। अत्र सिद्ध्यति सूत्रं तर्हि भिद्यते। अनन्तरं भाष्यकारः सूत्रभेदं न सहमानः कथयति, अथा न्यासमेव अस्तु, अथा समानकर्तृको पूर्वकाल इत्येव सूत्रमस्ति। अत्र भाष्यकारः पूर्वां कृताम् अनुपपत्तिं स्मारयति, ननु चोक्तं समानकर्तृकयो बहुषु अप्राप्तिः इति। तो या अनुपपत्तिः पूर्वं दत्ता आसीत् तस्य तु समाधानं नैव जातं, तर्हि यथा न्यासमेव अस्तु इति कथनेन कथं समाधानं भवितुमर्हेत्। भाष्यकारः समाददाति परिहृतम् एतत्, एतत् सर्वं परिहृतं। कथं? सिद्धं तु क्रियाप्रधानत्वात् इति। अत्र क्रियाप्रधानत्वात् इति यत् समाधानम् उक्तं तेनैव एतस्य समाधानं सञ्जातम्। प्रश्नः भवति, ननु चोक्तम् एवमपि लोकविज्ञानात् सिद्ध्यति, तस्य तु विषये अयं दोषः दत्तः वर्तते, तस्य समाधानं तु न कृतं वर्तते। यतो हि लोके तथा एवं भूतः प्रयोगः भवति, यः सर्वथा पूर्वं तस्य आनयनं भवति, सर्वस्य न भवति इत्यर्थः। अनेन उच्यते यत् नैष दोषः, अत्र दोषः सर्वेषामत्र ब्रजक्रियां प्रति पौर्वकाल्यत्वम्। कार्यम् इत्थं वर्तते, स्नात्वा भुक्त्वा पीत्वा शयित्वा ब्रजति इत्युक्ते सति तत्र एवं नास्ति। स्नात्वा स्नेत्वा भुक्त्वा इत्यत्र भुक्त्वा क्रियां प्रति स्नात्वा इत्यस्य पूर्वकालत्वं, पीत्वा इत्यस्मात् भुक्त्वा इत्यस्य पूर्वकाल एवं नास्ति। सर्वाः अपि एताः क्रियाः ब्रजिपूर्वाः सन्ति। ब्रजक्रिया पूर्वाः सर्वाः वर्तन्ते। तत्र ब्रजक्रिया निरूपित पूर्वत्वम् अत्र स्नात्वा इत्यपि वर्तते, भुक्त्वा इत्यत्रापि वर्तते, पीत्वा इत्यत्रापि वर्तते, शयित्वा इत्यत्रापि वर्तते।
अतः मुख्या क्रिया ब्रज क्रिया तत्पूर्वकालिक्याः क्रियाः याः सन्ति स्नात्वा भुक्त्वा पीत्वा शयित्वा प्रभृतयः ताः सर्वाः अपि क्रियाः तत्र ब्रज क्रिया निरूपित क्रियाः सन्ति पूर्वकालिक्याः अतः तेभ्यः अत्र ब्रज निरूपित पूर्वकालिकत्वमादाय तेभ्यः तृक्त्वा प्रत्ययः भविष्यति न कश्चन दोषः ब्रज क्रियां प्रति पूर्ण पौर्वकाल्यत्वं वर्तते स्नात्वा व्रजति भुक्त्वा व्रजति पीत्वा व्रजति एवं च कृत्वा प्रयोगः अपि अनियतः भवति स्नात्वा भुक्त्वा पीत्वा व्रजति स्नात्वा भुक्त्वा पीत्वा व्रजति इत्यपि भवितुमर्हति पीत्वा भुक्त्वा स्नात्वा व्रजति इत्यपि भवितुमर्हति एवं रूपेण एतस्य समाधानं दत्तं किन्तु एकं वाक्यम् अधुनापि तत्र अव्याख्यातं वर्तते किञ्च तत् यथा तत्र प्रयोगः भवति मुखं व्यादाय स्वपिति एतस्य समाधानं कथं स्यात् यतहि पूर्वं मुखव्यादानं भवति श्वापक्रिया पूर्वं भवति अनन्तरं मुखव्यादानं भवति अत्र मुखं व्यादाय सुपति इत्यत्र व्यादाय क्रिया स्वापक्रिया प्रति कथं पूर्वकालिका भवितुमर्हति इत्यपि अत्र प्रश्नः जायते तस्य विषये वार्तिककारः कथयति व्यादाय स्वपिति इत्युपसंख्यानम् अपूर्वकालत्वात् व्यादाय सुपति इति वाक्यस्यापि उपसंख्यानम् अर्थात् अपूर्वकालत्वेपि अत्र व्यादान तत्र पूर्वक दा क्रियां प्रति अत्र क्त्वा प्रत्ययः भवति अपूर्वकालत्वेपि इति विशिष्टतया व्याख्यानं करणीयं व्यादाय सुपति संख्यानं कर्तव्यं किं कारणं किं पुनः कारणं न सिद्ध्यति अपूर्वकालत्वात् पूर्वं हि असौ स्वपिति पश्चात् व्याददाति मुखम् इति दृश्यते सर्वत्र अतएव तथा प्रयोगः भवति अत्र समाधानं वदति वार्तिककारः न वा स्वप्नस्य अवरकालत्वात् न वा वक्तव्यं किं कारणं स्वप्नस्य अवरकालत्वात् तत्र स्वप्नम् अर्थात् स्वापक्रिया अनन्तरं भवति पूर्वं व्यादानक्रिया भवति अवरकालः स्वप्नः अवश्यम् असौ व्यादाय मुहूर्तमपि स्वपिति अर्थात् यस्मिन् समये तस्य शयनक्रिया भवति ततः अव्यवहितपूर्वमेव मुखव्यादानं भवति पूर्वम् अर्थात् मुखव्यादानम् अनन्तरं स्वापः तत्र क्षणमात्रकः कालः तत्र अपेक्षते किन्तु पूर्वकालिकी एव स्वापक्रिया भवति व्यादानक्रिया भवति अवरकालिकी च स्वापक्रिया एवं रूपेण एतस्य समाधानं भगवता भाष्यकारेण दत्तम् इत्थम् अतीव शोभनतया एतस्य भाष्यस्य स्वरूपं वर्तते एतस्मिन् सूत्रे अत्र भाष्यग्रन्थः यः वर्तते अत्र सर्वेषामत्र ब्रजक्रियां प्रति पौर्वकाल्यम् इति विषये अत्र कैयटः किञ्चित् स्वीयं व्याख्यानं वदति यत् सर्वेषामिति आख्यातवाच्यायाः क्रियायाः विशेष्यत्वात् प्राधान्यात् तां प्रति सर्वासां विशेषणत्वात् परस्परेण असंबन्धः यथोक्तं गुणानां च परार्थत्वात् असंबन्धः समत्वात् अर्थात यदुक्तं सर्वेषामत्र ब्रज क्रियायां पौर्वकाल्यत्वं तर्हि पौर्वकाल्यत्वं कथं स्यात् यतो हि प्रयोगः यः दृश्यते
स्नात्वा भुक्त्वा पीत्वा व्रजति। अत्र पूर्वकालत्वं केवलं स्नात्वा इत्यत्र वर्तते, न तु भुक्त्वा पीत्वा इत्यत्र। तर्हि कथं भवान् कथय सर्वेषाम् अत्र व्रजक्रियां प्रति पूर्वकाल्यत्वं? तस्य समाधानम् अत्र कृतवान्। यतो हि भुक्त्वा स्नात्वा पीत्वा एवं भूताः क्रियाः व्रजक्रियायाः विशेषणरूपाः वर्तन्ते। विशेषणं विशेष्यं प्रति अन्वेति, न तु विशेषणं विशेषणं प्रति अन्वेति। तस्नात्वा इत्यस्य व्रजक्रियायां, भुक्त्वा इत्यस्य व्रजक्रियायां, पीत्वा इत्यस्यापि व्रजक्रियायामेव अन्वयः। कथमिति चेत् उच्यते गुणानां च परार्थत्वात् असम्बन्धसमत्वात् सर्वासां विशेषणत्वात् परस्परेण कश्चन संबंधः नास्ति इति व्रजक्रिया निरूपित पूर्वत्वमेव स्नानक्रियायां, पानक्रियायां, भोजनक्रियायां, शयनादिक्रियायां भवति। सर्वाः एताः पूर्वकालिकाः क्रियाः व्रजक्रियां प्रति एव विशेषणत्वेन अत्र प्रयुक्ताः भवन्ति इति कृत्वा। एवं अत्र विचारः सञ्जातः। अवरकालः इत्यस्य विषये यद्यपि स्वप्नक्षणानां व्यादानात् पूर्वकालता, स्वप्नक्षणानां व्यादानात् पूर्वकालता, तथापि व्यादानानन्तरभावि स्वक्रियापेक्षं व्यादानस्य पूर्वकालत्वम् अस्ति। यतो हि स्वप्नानन्तरमेव व्यादानं भवति इति प्रायः दृश्यते। पूर्वं यदा स्वपिति तर्हि मुखं तत्र सम्पुटीकृत्येव स्वपिति, किन्तु यदा स्वापः भवति अनन्तरं तस्य मुखव्यादानं भवति इति दृश्यते। अतः भाष्यकारस्य कथनम् अवरकालः स्वप्नः, स्वप्नस्य अनन्तरकालत्वात् अवरकालः स्वप्नः अवश्यम् असौ व्यादाय मुहूर्तम् अपि स्वपिति इति कथनस्य स्वरूपम् अत्र व्याख्याति कैयटः। यद्यपि स्वप्नक्षणानां व्यादानात् पूर्वकालता दृश्यते, तथापि व्यादानानन्तरभावि स्वक्रियापेक्षं व्यादानस्य पूर्वकालत्वम्। व्यादानन्तरभावे, अनन्तरार्थ अव्यवहित पूर्व तत्र प्रक्रियापेक्षं व्यादानस्य पूर्वकालत्वम् अस्ति इति मुखं व्यादाय स्वपिति इति प्रयोगः सञ्जायते एव रूपेण कैयटः अत्र व्याख्यातवान्। नागेशभट्टः अत्र किंचित गुणानां च परार्थत्वात् इति विषये स्वीयम् अपरमपि चिन्तनं कथयति। प्रधान क्रिया अन्वये संभवति गुणभूत क्रिया अन्वयः अनुचितः इति रूपेण गुणानां च परार्थत्वात् इत्यस्य व्याख्यानं कृतवान्। अग्रे तत्र प्रत्येकानन्तरी विवक्षायाम् इष्टस्य असिद्धिम् आह इति विषये एवञ्च कृत्वा इति भाष्यकारः यः वदति, तत्र एवञ्च कृत्वा प्रयोगोऽपि अन्यतः भवति। स्नात्वा भुक्त्वा पीत्वा व्रजति, पीत्वा भुक्त्वा स्नात्वा व्रजति इति विषये भाष्य विषये अत्र नागेशभट्टः तेन प्रत्येकानन्तर्य विवक्षायां क्त्वा न साधुः इत्याहुः। अर्थात प्रत्येकानन्तर्य विवक्षायां, अर्थात प्रत्येकानन्तर्य विवक्षायां तत्र नास्ति, वृजक्रियानन्तर्य विवक्षायामेव साधु इति रूपेण समाहितम्। इत्थम् अत्र एतस्य सूत्रस्य व्याख्यानं सम्पूर्णं जायते। अग्रे तत्र सूत्रमस्ति विभाषाग्रे प्रथम पूर्वेषु। पूर्वम् एतस्मिन् विषये कीदृशं चिन्तनमस्ति काशिकाकारस्य तच्चिन्तनम् अस्माभिः अवलोकनीयमस्ति।
अत्र काशिकाकारः पूर्वं समादधाति विभाषा इति प्रयोग विषये उच्यते। यतो हि विभाषाः तिस्रः सन्ति, प्राप्त विभाषा, अप्राप्त विभाषा, प्राप्ताप्राप्त विभाषा। एतासु तिसृषु विभाषासु अत्र विभाषाग्रे प्रथम पूर्वेषु सूत्रे विभाषा कीदृशी इति विषये काशिकाकारः कथयति अप्राप्त विभाषेयम्। अर्थात् अत्र केनापि सूत्रेण एतस्मिन् अर्थे त्वा प्रत्ययस्य मूल प्रत्ययस्य प्राप्ति नासीत्। एतच्च सूत्रम् अत्र अग्रे प्रथम पूर्वेषु इति विषये अत्र त्वा प्रत्ययस्य अणमुल प्रत्ययस्य विधानं विदधाति। अतः अप्राप्तस्य विभाषा इति अप्राप्त विभाषा। तो आभीक्षणे इति अत्र न अनुवर्तते। यतो हि आभीक्षणे इति तो आभीक्षणे णमुल्च इति सूत्रेणैव णमुल प्रत्ययः त्वा प्रत्ययः सिद्धः। फलतः अत्र आभीक्षणार्थः अत्र विवक्षितः नास्ति कृत्वा अत्र न अनुवर्तते। अग्रे प्रथम पूर्वः इत्येतेषूपपदेषु समानकर्तृकयोः पूर्वकाले धातोः त्वाणमुलौ प्रत्ययौ विभाषा भवतः इति सूत्रार्थः। अर्थात् समानकर्तृको पूर्वकाले इति संपूर्णं सूत्रम् अत्र अनुवर्तते। तो यत्र अग्रे इति प्रथमे इति पूर्वे इति एतानि पदानि उपपदत्वेन प्रयुक्तानि स्युः तत्र समानकर्तृकयोः पूर्वकाले धातोः त्वा प्रत्ययस्य णमुल प्रत्ययस्य क्रमशः विधानं भवति विकल्पेन। अग्रे भोजं व्रजति, अग्रे भुक्त्वा व्रजति, प्रथमं भोजं व्रजति, प्रथमं भुक्त्वा व्रजति, पूर्वं भोजं व्रजति, पूर्वं भुक्त्वा व्रजति। एवं रूपेण एते प्रयोगाः अत्र प्रदर्शिताः। पूर्वम् अग्रे इत्यस्य प्रयोगः, अनन्तरं प्रथमम् इत्यस्य प्रयोगः, अनन्तरं पूर्वम् इत्यस्य प्रयोगः वर्तते। विभाषाग्रहणम् एताभ्यां मुक्ते लडादयोऽपि यथा स्युः। विभाषा इत्यस्य का आवश्यकता वर्तते तद्विषये उच्यते। यदा तत्र एतौ प्रत्ययौ न भवतः तर्हि लडादयः ये प्राप्ताः लकाराः ते भवन्ति। यथा अग्रे भुङ्क्ते ततो व्रजति। एवं रूपेण अत्र प्रश्नः अपि जातः, ननु च वासरूप इति भविष्यति। अर्थात् वासरूपो स्त्रियाम् इति सूत्रेण अत्र असरूपवाद प्रत्ययः विकल्पेन बाधकः भवति इति कथनात् यदा णमुलौ एतौ प्रत्ययौ एकदा भवतः असरूप प्रत्ययात् तत्र लडादयोऽपि भविष्यन्ति। तर्हि यत्र विभाषाग्रहणस्य का आवश्यकता। ननु च वासरूप इति भविष्यति। त्वाणमुलौ यत्र सः विधीयेते तत्र वासरूप विधिर्नास्ति इति इत्येतत् अनेन ज्ञाप्यते। अर्थात् तत्र णमुल प्रत्यययोः यत्र एवं भूतं विधानं वर्तते तत्र अनेन विधानेन कल्प्यते यत्र त्वाणमुलौ सह विधीयेते तत्र वासरूप विधि इति नियमस्य प्रयोगः न भवति। अनेन ज्ञाप्यते। तेन आभीक्षणे लडादयो न भवन्ति। तेन किं भवति, आभीक्षणे लडादयः न भवन्ति इति अनेन एतस्य ज्ञापनस्य अत्र फलं भवति। प्रश्नः भवति, उपपदसमासः कस्मान्न भवति। अत्र उपपदसमासः स्यात्। उच्यते उक्तं तत्रैव एवकारस्य प्रयोजनम्। तत्रैव एवकारस्य प्रयोजनम्। अमैव यत्तुल्यं यत्तुल्य विधानम् उपपदं तत्समस्यते। अमैव यत्तुल्य विधानम् उपपदं तत्समस्यते अन्यत् न समस्यते इत्यर्थः। अनेन रूपेण अत्र उपसमाद विषयेपि अत्र समाहितं भगवता भाष्यकारेण।
तो इत्थम एतत् सूत्रस्य व्याख्यानम् अत्र काशिका ग्रंथे विहितम्। पश्यामस्तावत् वयम् अत्र भाष्ये कीदृशः विचारः समागतः तस्मिन् सूत्रे। भाष्यकारः पूर्वं विभाषा विषये एव शङ्कते किमयं प्राप्ते विभाषा आहुस्वित अप्राप्ते। अत्र विभाषा कीदृशी वर्तते, प्राप्ति विभाषा वर्तते, अप्राप्ति विभाषा वर्तते। अत्र पुनः प्रश्नस्य उपरि प्रश्नः भवति, कथं च प्राप्ते कथं वा अप्राप्ते। यतोहि भवतः अयं प्रश्नः यः वर्तते यत्र अत्र प्राप्ति विभाषा प्राप्ते विभाषा वर्तते, अप्राप्ते वा विभाषा वर्तते, तर्हि भवता एवं विचारितं भवेत् अत्र प्राप्त विभाषा भी भवितुमर्हति, अप्राप्त विभाषा भी भवितुमर्हति। तर्हि कथं च प्राप्ते विभाषा कथं च अप्राप्ते विभाषा इति पूर्वम् एतस्य विषये भवान् निरूपयतु। भाष्यकारः एतस्य स्वीयस्य प्रश्नस्य उत्तरं वदति, आभीक्षणे इति वा नित्ये प्राप्ते अन्यत्र च अप्राप्ते। अर्थात आभीक्षणे अर्थे आभीक्षणे णमुल च इति सूत्रेण अत्र नित्य प्राप्तिर्भवति णमुल प्रत्ययस्य क्त्वा प्रत्ययस्य। तत्र एतत् सूत्रं विकल्पेन विधानं विदधाति अग्रे पूर्वे इत्यादि एतस्मिन् विषये उपपद विषये। अन्यत्र वा अप्राप्ते, अन्यत्र अर्थात यत्र अभीक्षणार्थः नास्ति तत्र क्वचित् प्राप्तः नास्ति केनापि सूत्रेण, अतः तत्र अनेन सूत्रेण यद् विधानं भवति तत्र अप्राप्त विभाषा वर्तते। पुनः प्रश्नः भवति, किञ्चातः अनेन किम् आयातम्? यदि प्राप्ते आभीक्षणे अनिष्टा विभाषा प्राप्ता अन्यत्र च इष्टा न सिद्ध्यति। अर्थात यत्र प्राप्ते आभीक्षणे अनिष्टा विभाषा, अनिष्टा नाम तत्र अनभिलषिता विभाषया वर्तते स प्राप्नोति, अन्यत्र च इष्टा न सिद्ध्यति, एवं रूपेण अत्र वर्तते। तो अत्र आभीक्षणे यत्र विभाषा इष्टा नास्ति तत्प्राप्नोति, अन्यत्र च इष्टा अर्थात अभीक्षणे अर्थे तत्र न विवक्षिता तत्र न प्राप्नोति न सिद्ध्यति। यथा अप्राप्ते, यथा प्राप्ति इति विषये कथयति, अग्रादिषु अप्राप्त विधेः समास प्रतिषेधः। अग्रादिषु अप्राप्त विधेः, यत्र अप्राप्त विधि वर्तते तत्र अग्रादिषु अग्रे पूर्वे प्रथमे प्रथमम् इत्यत्र अत्र उपपद समासः न भवति, तस्य प्रतिषेधः अग्रादिषु अप्राप्त विधेः समास प्रतिषेधः अर्थात उपपद समास प्रतिषेधः वक्तव्यः। अग्रदाशु अप्राप्त विधेः समास प्रतिषेधः वक्तव्यः। प्रश्नः भवति स तर्हि प्रतिषेधः वक्तव्यः। भाष्यकारः तत्र समाधानादि न वक्तव्यः। कथं न वक्तव्यः? कथयति उक्तं वा, एतस्मिन् विषये तत्र समाधानं कथितं वर्तते। उक्तमेतत् अमैवाव्ययेन इत्यनेन एव करणस्य प्रयोजनम्। अर्थात अत्र अमैव अव्ययेनैव अत्र समासः भवति, अन्येन न भवति। तो अनेन अमैवाव्ययेन इति यत् कथनं वर्तते तेन अमैवाव्ययेन इति एवकारस्य एवकारग्रहणस्य प्रयोजनम् एतद् वर्तते। अमैव अव्ययेन यत् तुल्यविधानम् उपपदं तत्र समासो यथा स्यात्, अत्र अम च अन्येन च यत् तुल्यविधानम् उपपदं तत्र मा भूत्, एवं रूपेण एतस्य उपपद समासस्य अत्र खण्डनं विहितं, यथा उपपद समासः अत्र न भवति, एवं रूपेण एतस्य समाधानमस्ति। इत्थम् एतस्य सूत्रस्य विचारः अत्र सञ्जातः। अग्रे सूत्रं वर्तते, तत्र एकम् अपरमपि चिन्तनीयमस्ति, यत् एतस्मिन् विषये तत्र उक्तं वा इति उक्तं वा इत्यत्र विषये अत्र कैयटः एवं नागेशभट्टः एतौ द्वावपि किञ्चित्
विशिष्टं व्याख्यातवन्तौ। तत्र कैयटः न वक्तव्यः इति विषये वदति। एवमेव तथैव नागेशभट्टोऽपि कः पुनः इति विषये तत्र समाददाति, वयं पश्यामस्तावत्। न वक्तव्य इति अत्र अप्राप्त विभाषात्वम् अनेन दृढयति, अर्थात अप्राप्त विभाषा एव वर्तते, प्राप्त विभाषा नास्ति। न वक्तव्यः इत्यनेन भाष्यकारः दृढयति। पूर्व प्रतिषेधाच्च अग्रादिषु आभीक्षणे नित्याभ्यां क्त्वाणमुल्भ्यां भाव्यम इति उभयत्र विभाषा इयं न भवति। ननु च णमुलि अप्राप्ते क्त्वा प्राप्ते तु समानादि सूत्रेण प्राप्ते सति आरंभत्वात् उभयत्र विभाषा इयम् उक्ता इत्यपि वक्तुं शक्यते। उच्यते नैतदस्ति, एतत् समाधानं न भवितुमर्हति। समानादि सूत्र विहितं क्त्वां प्रति विभाषा ग्रहणम् अनर्थकमेव। कथम अनर्थकम? वासरूप इत्यनेन पक्षे लडादिनं सिद्धत्वात्। पुनः प्रश्नः भवति, कः पुनः त्वः समानादि सूत्र विहितानां विशेष इति चेत् णमुल सहितत्वमेव विशेषः। यतो हि समान करते पूर्वकालिक सूत्रेण केवलं त्व प्रत्ययः विधीयते। आभीक्षणे णमुल च इत्यनेन णमुल सहितत्वम् अत्र त्व प्रत्ययस्य वर्तते इति विशेषः वर्तते। अमूल सहितः त्वा विधौ विभाषा श्रुतिः इह उपादीयमाना ज्ञापकार्थः संपद्यते। सा ज्ञापयते त्वाणवुलौ यत्र सह विधीयेते तत्र वासरूप विधिर् न भवति इति चिन्तनमस्ति। तेन आभीक्षणे पूर्वकाले लडादयो न भवन्ति, तत्र केवलः लडमुल अभिधीयेत, लडमुल विधीयेत। विभाषा श्रुति अभिमतम अर्थम ज्ञापयितुं न क्षमेत इति अक्तोपि अनुवादः कर्तव्यः एवं रूपेण कैयटः स्वकीयं समाधानम् अत्र दत्तवान्। नागेशभट्टः उक्तं वेति इति विषये वा शब्दः अत्र चार्थे बोध्यः। उक्तं वर उक्तं च एवं रूपेण करणीयम्। अवचने वैकल्पिक हेतुत्वन्तरानुक्तेः, अतः उक्तं वैतिने वैकल्पिकत्वम् आगच्छति, अतः तत्र वा शब्दः चार्थे वर्तते, वैकल्पिकार्थः नास्ति इति तस्य समाधानम् अत्र कृतम्। अनन्तरं किमपि अधिकं नास्ति इत्युक्त्वा एतस्मिन् विषये अधिकं चिन्तनीयं न वर्तते। अधुना वयं तत्र स्वादुमि णमुल् इति विषये चिन्तयामः। स्वादुमि णमुल् इति विषये तत्र तावत् काशिकाकारः किं कथयति तत्र वयं पश्यामः। समान कर्तृको पूर्वकाले क्रिया इति च अनुवर्तते तस्मिन् सूत्रे, अर्थात् समान कर्तृको पूर्वकाले इति संपूर्णं सूत्रं वर्तते। कर्मण्याकोशे क्रियः खमुय इति सूत्रात् क्रियः इति पदस्य अनुवृत्तिर् भवति। स्वादुमि इति अर्थग्रहणम् अत्र वर्तते। स्वाद्वर्थेषु उपपदेषु क्रियः णमुल प्रत्ययः भवति। अत्र एवं एतस्य सूत्रस्य अर्थः स्वाद्वर्थेषु उपपदेषु। स्वादर्थकाः ये शब्दाः ते उपदत्पुदत्वेन यदा स्युः तदा क्रिय धातोः णमुल प्रत्ययः भवति। स्वादुं कारं भुङ्क्ते, संपन्नं कारं भुङ्क्ते, लवणं कारं भुङ्क्ते। स्वादुमि मकारांत निपातनम ईकारा भावार्थम च्वन्तस्याप् मकारार्थम दीर्घाभावार्थम च अस्वाद्वीं स्वादीं कृत्वा भुङ्क्ते इति स्वादुं कारं भुङ्क्ते वासरूपेण क्त्वापि भवति स्वादुं कृत्वा भुङ्क्ते एवं रूपेण। तात्पर्यं किमस्ति अत्र स्वाद्यर्थेषु उपपदेषु अत्र क्रियः णमुल् प्रत्ययः भवति इत्युक्तमेव।
स्वादुं का अत्र किं भवति स्वादर्थकः यः शब्दः तत्र मकारान्तः इति भवति तत्र स्वादुम् इति स्वादुम् इति भवति स्वाद्वर्थे इति स्वादुम् इति भवति अतएव स्वादुं का तत्र एवं क्री धातुः णमुल् प्रत्यय णमुल् इत्यत्र अम् इत्यवशिष्यते वृद्धौ सत्यां स्वादुं कारम् इति भवति अत्र मकारस्य स्वादुम् इति मकारस्य तत्र अनुस्वारे परसवर्णे कृते स्वादुं कारं भुङ्क्ते इति भवति एवं संपन्नं कारम् इत्यत्र संपन्न शब्दः संपन्नं कृत्वा भुङ्क्ते इति संपन्नं कारं भुङ्क्ते इत्यत्र अत्रापि अत्र उम् इति मकारान्त निपातनं भवति स्वादुम् इति मकारान्त निपातनम् अतएव अत्र कथयति अत्र स्वादुम् इति मकारान्त निपातनं किमर्थं निपातनार्थम् अत्र कृतं वर्तते ईकाराभावार्थं यत्र ईत्वं न भवेत् कुत्र ईत्वं भविष्यति च्वन्तस्य मकारार्थं दीर्घाभावार्थं च यह च्वन्त शब्दः भवति अर्थात् यत्र ची प्रत्ययान्तः यः वर्तते तत्रापि मकारः स्यात् दीर्घः न स्यात् ईत्वं न स्यात् तदर्थम् अत्र मकारान्त निपातनं क्रियते तेन अस्वाद्वीं स्वाद्वीं कृत्वा भुङ्क्ते इति विषये अत्र प्रयोगः भवति स्वादुं कारं तत्रापि स्वादु शब्दात् मकारान्त निपातनं कृत्वा स्वादुं कारं भुङ्क्ते इत्येव भवति वासरूपेण क्त्वापि भवति यतोहि अपवाद प्रत्ययः वैकल्पिकेन बाधकः भवति वासरूपो स्त्रियम् इति रीत्या तेन स्वादुं कृत्वा इत्यभवति अत्र क्री धातोः अत्र क्त्वा प्रत्ययः संजातः वासरूपो स्त्रियम् इति व्यवस्थाया अत्र णमुल् प्रत्ययः न भवति तुमर्थाधिकारा च सर्वम् एते भावे प्रत्ययः तुमर्थ तुमर्थे इति सूत्रे तुमर्थे सेन सेन इति सूत्रेण अत्र तुमर्थ इत्यस्य अधिकारः वर्तते तुमर्थ अत्र भावः एव पूर्वं कथितः एव वर्तते फलतः सर्वेपि एते प्रत्ययाः भावे भवन्ति यद्येवं स्वादुं कारं भुङ्क्ते देवदत्तः इति णमुला कर्तुः अनभिधानात् स्वादुं कारं भुङ्क्ते देवदत्तः इत्यत्र णमुल् प्रत्ययेन देवदत्तनिष्ठस्य कर्तुः अनभिहितत्वात् कर्तरि कस्मात् तृतीया न भवति इति प्रश्नः भवति तदा उच्यते भुजि प्रत्ययेन अभिहिता कर्ता भुङ्क्ते इत्यत्र त प्रत्ययेन सः कर्ता अभिहिता वर्तते तत्र तृतीया न भवति न च अस्मिन् प्रकरणे शक्तिशक्तिमरो भेदो विवक्षते समानकर्तृकत्वेन विरुध्यते अत्र प्रकरणे शक्तिसमो भेदः न विवक्षते अन्यथा किं स्यात् समानकर्तृकत्वमेव विरुद्धं स्यात् इति कृत्वा एतादृशः व्यवहारः प्रधान शक्त्यविधाने वा गुणशक्ति अभिहितवत् प्रकाशते इत्यर्थः यद्यपि प्रधान शक्त्यभिधाने वा गुणशक्ति अभिहितवत् प्रकाशते इत्यपि कश्चन नियमः तेन नियमेन अत्र प्रधान शक्ति अर्थ भुङ्क्ते इत्यत्र त प्रत्ययः वर्तते सा प्रधान क्रिया भुङ्क्ते इति क्रिया ते तया क्रियया देवदत्तनिष्ठस्य कर्तुः अभिधानात् अत्र गुणशक्तिया वर्तते भोजनक्रिया तत्र स्वादुं कृत्वा इति क्रिया तत्र अनभिहितेपि सा शक्ति अपि अनभिहितवत् प्रकाश्यते एवं रीत्या एतस्य समाधानम् अत्र विहितं तत्र काशिकाकारेण वयं पश्यामस्तावत् भाष्ये कीदृशः विचारः समागतः एतत् समाधानम् अयं विचारस्तु वर्तते काशिकाकारस्य अत्र भाष्यकारः अत्र विचारयति किमर्थं स्वादुमि मकारान्त निपातनं क्रियते न खमूय प्रकृतः सह अनुवर्तिष्यते अर्थात स्वादुम इत्यत्र स्वादुम एवं रूपेण तत्र मकारान्त निपातनं कथं क्रियते इति प्रश्नः न खमूय प्रकृतः खमु अत्र स्यात् खमु इत्यनेन सः अनुवर्तिष्यते यथा यथा तत्र खमु इत्यत्र तथैव तस्यापि तत्र अनुवर्तनं स्यात् उच्यते स्वादुमि मान्त निपातनम् ईकाराभावार्थं यथा तत्र चिन्तनं कृतं यथा ची प्रत्यय कृते सति
तत्र ईत्वं न स्यात् दीर्घं न स्यात् एतदर्थम् अत्र मान्तनिपातनं कृतं वर्तते। स्वादिमीति मान्तनिपातनं क्रियते किं प्रयोजनम् ईकाराभावार्थम् ईकारो मा भूत् स्वाद्वीं कृत्वा यवागुं भुङ्क्ते। ईकारः नाम तत्र ङीत्वं ङीपादिकं न स्यात् स्वाद्वीं कृत्वा यवागुं भुङ्क्ते। अत्र वो तो गुणवचना है तेन स्वाद्वीं कृत्वा यवागुं भुङ्क्ते इति अपि स्यात् स्वादुकारं यवागुं भुङ्क्ते इति स्यात्। च्वन्तस्य वा मकारान्तार्थत्वं तत्र एकं समाधानं जातं यत् ईकार निवृत्त्यर्थं। द्वितीयं समाधानं वदति च्वन्तस्य च मकारान्तार्थत्वं। च्वन्तः यः शब्दः वर्तते तत्रापि तत्र मकारान्त स्वरूपं स्यात् इत्यर्थः। अस्वादुं स्वादुं कृत्वा स्वादु कृत्वा भुङ्क्ते इति स्वादुकारं भुङ्क्ते इत्येव स्यात्। आचतुमनः समानाधिकरणे तुमुनः यावत् अत्र समानाधिकरणे एव एतस्य प्रयोगस्य स्थितिर्भवति तेन आचतुमनः प्रत्ययः समानाधिकरणे वक्तव्यः। केन समानाधिकरणेन अनुप्रयोगेण अनुप्रयोगेण समानाधिकरणे एते प्रत्ययः आचतुमुनः सर्वे वक्तव्याः। अतः प्रयोजनं किमस्ति स्वादुकारं यवागुर्भुज्यते देवदत्तेन। देवदत्ते तृतीया यथा स्यात् किंच कारणं न स्यात् णमुला विहिता कर्ता। णमुला अत्र अभिहिता कर्ता तृतीया न स्यात्। किंच कारणं न स्यात् णमुला अभिहिता कर्ता इति। णमुला अत्र कर्ता अभिहिता भवति तेन अत्र प्रथमा एव स्यात् स्वादुकारं यवागुः भुज्यते अत्र तृतीया देवदत्तेन अत्र तृतीया न स्यात्। अत्र पुनः प्रश्नः भवति ननु च भुजि प्रत्ययेन अनभिहितः कर्ता इति कृत्वा अनभिहिताश्रयः विधिर्भविष्यति। यतो हि भुज धातुः यः वर्तते तस्मात् तत् कर्मणि लकारः वर्तते। कर्मणि लकारस्य सत्वात् अत्र कर्ता अनभिहिता वर्तते तस्य अनभिहितत्वात् तृतीया विभक्तिर्भविष्यति न कश्चन दोषः इति तत्र समादधाति। ननु च भुजि प्रत्ययेन अनभिहिता कर्ता इति कृत्वा अनभिहिताश्रयः विधिर्भविष्यति तृतीया इति तत्र समाधानं दत्तं। तस्य विषय उच्यते यदि सति अभिधाने च अनभिधाने च यदि सति अभिधाने च अनभिधाने च कुतश्चित् अनभिधानम् इति कृत्वा अनभिहिताश्रयः विधि भविष्यति तृतीया। यदा एवं स्थितिः वर्तते तत्र अभिधाने च अनभिधाने च कुतश्चित् अनभिधानम् इति कृत्वा कुतश्चित् अनभिधानं तीर्थे अनभिहिताश्रयात् अत्र विधिर्भविष्यति तृतीया। यवाग् एवं यवाग्भ्यां द्वितीया प्राप्नोति। यतो हि तत्र यवागु इत्यत्र कदाचित् द्वितीया कदाचित् तृतीया प्रथमा कदाचित् द्विवचनम् अत्र यवाग्वाम् इति द्वितीया प्राप्नोति। किं कारणम् णमुला अनभिहितं कर्म अत्र अनभिहितं वर्तते अतः अत्र द्वितीया स्यात्। अत्र एवं उच्यते यदि पुनरयं कर्मणि विज्ञायेत नैवं शक्यम्। अत्र कर्मणि विज्ञायेत यदि पुनरयं कर्मणि विज्ञायेत तर्हि किं स्यात् नैवं शक्यम्। यही स्वादुकारं यवागुं भुङ्क्ते देवदत्तः इति यवाग्वां द्वितीया न स्यात्। अत्र द्वितीया न भवेत्। किं कारणं णमुला विहितं कर्मेति। अत्र णमुल प्रत्ययेन कर्म अभिहितं वर्तते अतः अत्र द्वितीया न स्यात् इति अत्र समाधानं दत्तं वर्तते। यद्यपि एते सर्वे पूर्वपक्षत्वेन गृहीताः वर्तन्ते समाधानम् एतस्य एवं नास्ति अग्रे तस्य समाधानं भविष्यति। ननु च भुजि प्रत्ययेन अनभिहितं कर्मेति। भुजि प्रत्ययेन तत्कर्म अनभिहितं वर्तते। अनभिहितत्वात् तत्र तु अनभिहिताश्रयः अत्र विधिर्भविष्यति द्वितीया स्यात्। यवागुं यस्वादुकारं यवागुं भुङ्क्ते देवदत्तः इति भवितुमर्हति। पुनः अत्र विचारः भवति यदि सति अभिधाने च अनभिधाने च कुतश्चित् अनभिधानमिति कृत्वा अनभिहिताश्रयः विधिर्भविष्यति द्वितीया
देवदत्तेऽपि तृतीया प्राप्नोति। किं कारणम्? अणमुला अनभिहिता कर्ता इति। अत्र उच्यते यथा अनेन अक्त्वायाम् अर्थः पक्वौदनो भुज्यते देवदत्तेन। यथा अनेन अक्त्वायाम् अर्थः, यथा अक्त्वा प्रत्यय प्रयोग अर्थः भवति पक्वौदनः भुज्यते देवदत्तेन। अत्र पक्व शब्दः यः वर्तते तत्र ओदनिष्ठः कर्म तत्र पक्व इति शब्दे ओदनिष्ठ कर्म तत्र अभिहिता वर्तते। पक्व उदनः भुज्यते देवदत्तेन। बाढम् अर्थः भवतु नाम एवं भवतुमर्हति, किन्तु देवदत्ते तृतीया यथा स्यात्, देवदत्ते तृतीया स्यात् तथा अत्र करणीयं। किंच कारणं न स्यात्? त्वया अभिहिता कर्ता, त्वा प्रत्ययेन कर्ता अभिहिता भवति। ननु च भुजि प्रत्ययेन अनभिहिता कर्ता। त्वा इत्यनेन भवतु नाम सह अभिहिता स्यात्, किन्तु भुजि प्रत्ययेन अनभिहिता कर्ता इति कृत्वा अनभिहिताश्रयात् विधिर्भविष्यति तृतीया। पुनः सः प्रश्नः आगतः। उच्यते यदि सति अभिधाने च अनभिधाने च कुतश्चित् अनभिधानमिति कृत्वा अनभिहिताश्रयः अत्र विधिर्भविष्यति तृतीया। ओदने द्वितीया प्राप्नोति। किं कारणं? तत्र तिव्यानभिहितं कर्म यदि पुनः अयं कर्मणि विज्ञायेत नैवं शक्यम्। यही पक्वा ओदनम पक्वौदनं भुङ्क्ते देवदत्तः इति ओदने द्वितीया न स्यात्। किंच कारणेन न स्यात्? तया विहितं कर्म, त्वया विहितं कर्म इति। पुनः तत्समाधानं दत्तम्। अग्रे तत्र उच्यते ननु च भुजि प्रत्ययेन अनभिहितं कर्म इति कृत्वा अनभिहिताश्रयः विभक्तिर्भविष्यति द्वितीया। यदि सति अभिधाने च अनभिधाने च कुछ अनभिधान विकृत्वा अनभिहिताश्रयः विधिर्भविष्यति द्वितीया। देवदत्ते तृतीया प्राप्नोति। किं कारणं? त्वया अनभिहिता कर्म इति। अथ अनेन एतत् सर्वम् आदाय अनेन इत्थम् आयातं यत् क्त्वा प्रत्ययः तत्र कर्तरि भवति चेत् कर्ता उक्तः भवति। क्त्वा प्रत्ययः कर्मणि भवति चेत् कर्म उक्तः भवति, कर्म उक्तं भवति। अनेन इत्थम् आयातं चेत् क्त्वा प्रत्ययेन, क्त्वा जैसा भुक्त्वा व्रजति एवं रूपेण वर्तते। देवदत्तः भुक्त्वा व्रजति। अत्र व्रजति क्रियाया तत्र ति इति क्रियाया कर्ता तत्र उक्तः भवति। अतः तत्र उक्ते कर्तरि प्रथमा भवति। अत्र त्वा क्रियाया अत्र चेत् कर्ता तत्र कर्मणि उक्ता प्रत्ययः भवति इति कर्म उक्तः स्यात् तत्र प्रथमा स्यात् एवं कर्तरि च तृतीया स्यात् एवं रूपेण तत्र एते विकल्पाः तत्र उत्थापिताः। तर्हि अत्र प्रश्नः मुख्यः उदेति यत् क्त्वा प्रत्ययः कर्मणि वा विधीयते कर्तरि वा विधीयते। एतस्य चेत् समाधानं स्यात् तर्हि अन्येषामपि समाधानं सम्यक्तया भवितुमर्हति इति कृत्वा अत्र विचारः भवति। तेन अत्र तमेव विचारमादाय अनेन समाधानेन सर्वेषां समाधानं भवति। किंच तत् समाधानं तदुच्यते। अत्र तुमर्थ इति तत्र तुमर्थ विषये एतेषां तत्र अर्थः कः करणीयः, क्त्वा प्रत्ययस्य कः अर्थः, अनेन तत्र विचारः भवति। अथ अनेन तुमुन्नर्थः भोक्तुम् ओदनः पच्यते देवदत्तेन। बाढम् अर्थः देवदत्ते तृतीया यथा स्यात्। किंच कारणं स्यात्? तुम्ना अभिहिता कर्ता इति। ननु च पचि प्रत्ययेन अनभिहिता कर्ता इति कृत्वा अनभिहिताश्रयः विधिर्भविष्यति तृतीया। यदि च सति विधाने च अनविधाने च कुतश्चित् अनविधानम् इति कृत्वा अनविधानात् आश्रयः विधिर्भविष्यति तृतीया। ओदने
ओदने द्वितीया प्राप्नोति किं कारणं तुमुना अनभिहितं कर्मेति कृत्वा यदि पुनः अयं कर्मणि विज्ञायेत नैवं शक्यम् इह भोक्तुम् ओदनं पचति देवदत्त इति ओदने द्वितीया न स्यात् किंच कारणं न स्यात् तुमुना अभिहितं कर्म तो अनेन आयातं यत् तुमुन् इत्यपि क्त्वा इत्यपि न च कर्मणि भवति न च कर्तरि भवति न च पचि प्रत्ययेन अभिहितं कर्मेति अनभिहिताश्रयः विधिर् भविष्यत् द्वितीया यदि सति अनविधाने च अनविधाने च कुतश्चित् अनविधानमिति कृत्वा अनभिहिताश्रयः विधिर्न भविष्यत् द्वितीया देवदत्ते तृतीया प्राप्नोति किं कारणं तुमुना अनभिहितः कर्ता अथ अनेन इहार्थः पक्वोदनं ग्रामो गम्यते देवदत्तेन वाढमर्थः देवदत्ते तृतीया यथा स्यात् किंच कारणं न स्यात् त्वया अभिहितं कर्तेति ननु च गमि प्रत्ययेन अनभिहिता कर्ता इति कृत्वा अनभिहिताश्रयः विधिर्भविष्यति तृतीया यदि सति अभिधाने च अनविधाने कुश्चित् अनविधानमिति कृत्वा अनभिहिताश्रयः विधिर्भविष्यति तृतीया यदुक्तम् ओदने द्वितीया प्राप्तुं स इह दोषो न जायते तत्तर्हि वक्तव्यं मा च तुमनः समानाधिकरण अर्थात् तुमनः समानाधिकरण इति न वक्तव्यं न वक्तव्यं तत्तर्हि वक्तव्यं मा च तुमनः समानाधिकरण एवं अत्र समाधानं दत्तं यत् तत्तर्हि वक्तव्यं मा च तुमनः समानाधिकरणे न भवति एवं वक्तव्यं तदा उच्यते न वक्तव्यम् अव्ययकृतः भावे भवन्ति इति भावे अर्थात अव्ययकृतो भावे इति सूत्रेण एते सर्वे प्रत्ययाः ये अव्ययकृताः वर्तन्ते ते सर्वे भावे भवन्ति यथा क्त्वा प्रत्ययः अत्रापि एतस्यापि अव्ययसंज्ञा क्त्वान्तस्य भवति अक्त्वातो शुनकशुनः एवं तुमुनिति प्रत्ययस्यापि भवति एवं तत्र णमुल प्रत्ययान्तस्यापि अव्ययसंज्ञा भवति णमुल प्रत्ययः तुमुन् प्रत्ययः क्त्वा प्रत्यये ते सर्वे प्रत्ययाः भावे भवन्ति यदा भावे भवन्ति तर्हि कर्ता अपि अनुक्तः भवति कर्म अपि अनुक्तं भवति अतः एवं रीत्या यदा अयं प्रयोगः भवति यत् अत्र देवदत्तः भोक्तुम् ओदनं पचति तदा अत्र न कश्चन दोषः यतोहि ओदननिष्ठं यत्कर्म तदपि अनुक्तं वर्तते देवदत्त निष्ठा यः कर्ता सोऽपि तत्र उक्तः भवति फलतः अत्र देवदत्त इत्यत्र प्रथमा विभक्तिर्भवति ओदन इत्यत्र द्वितीया विभक्तिर्भवति कश्चन दोषो न जायते अव्ययकृतो भावो भवन्ति इति भावे भविष्यन्ति प्रश्नः भवति किं वक्तव्यमेतत् अर्थात यद् भवान् कथयति यत्र अव्ययकृताः सर्वे भावे भवन्ति तर्हि एतत् समाधानं किं समादरणीयं वा उच्यते नहि यदा नोच्यते तर्हि समाधानं कथं स्यात् कथम् अनुच्यमानं गंसते तदा उच्यते तुमूर्थ इति तुमर्थ इति तुमर्थे सेन सेन इति सूत्रेण एतेषु सर्वेषु सूत्रेषु तुमर्थे इत्यस्य अनुवृत्तिर्जायते तुमर्थः तत्र भावः निश्चितः इति पूर्वमेव एतस्य समाधानं सञ्जातं वयम् एतस्मिन् विषये तत्र विचारं तत्र पूर्वमेव कृतवन्तः अतः एतदेव तत्र स्वीकरणीयं यत्र एतेषां णमुल् प्रत्ययः खमु प्रत्ययः एवं तत्र तुमुन् प्रत्ययः क्त्वा प्रत्यये ते सर्वे प्रत्ययाः भावे एव भवन्ति न तु कर्तरि न तु कर्मणि इति विचारणीयम् एवं रीत्या एतस्य सूत्रस्य व्याख्यानं भवति सर्वेभ्यो नमः जयतु संस्कृतं जयतु भारत।